ओम पुरुषस्तूक्तं प्रारंभः। ओम तच्चं योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ओम शान्तिः शान्तिः शान्तिः। ओम सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् स भूमिन् विश्वतो कृत्वा अन्त्यतिष्ठशाङ्गुलं पुरुषं ये वेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषाणः यदन्नेतानिरोहति एतामानस्य महिमान् अधोज्जायगुं चं पुरुषं पादोस्य विश्वभूतानि त्रिपादास्यामृतं दिवि त्रिपादूर्ध्वा उद्धैपुरुषः पादो स्नेहा भवात्मनः ततो विश्वाज्या विक्रमात् शासनानसे अपि तस्मात् विराड अजायत विराजोऽधिपुरुषः स जातो अन्तरिच्यत पश्चात् भूमिर्मदोत्पुरः यत्पुरुषेण विशा देवा यज्ञमतन्वता वसन्तो आस्यातीरासीदाज्यं ग्रीष्म युद्धशरद्दवि सप्तास्य सप्तरिताया त्रिसप्तसमिदं कृता देवा यज्ञमतन्वता अवद्धान् पुरुषं पशुं त्वं यज्ञं वरिष्विन् प्रोक्षान् पुरुषमाजातमग्रता तानि देवा अजायन्तां साध्या ऋषचये तस्माद्यज्ञः सर्वहुतः सम्भृतं वृषभाद्यं पशुगुं चक्रे वायुव्यान् अरण्यान् ग्राम्यान् च ये तस्माद्यज्ञः सर्वहुतः ऋचस्सामानि जग्निरे चन्दगुं जग्निरे तस्मात् यजस्तस्मादजायत तस्माद्दश्वा अजायन्ताम् एके चो भयादता गावो हज्जग्निरे तस्मात् ज्ञाता अजावया यत्पुरुषं व्यदुदुं कदिदान् व्यकल्पयान् मुखं कीमस्य कौ बाहु कावूरो पादो पुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यकृता ऊरु तदस्य यद्वैश्या पद्यगुं शूद्रो अजायत चन्द्रमा मनसोज्जाता चक्षः सूर्यो अजायत मुखादीन्द्राग्निश्वर्च प्राणुर्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्णोद्यो समवर्तिता पाद्यार्भूमिर्दिशस्तोत्रात् तदा लोकगुं विकल्पयान् वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसास्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विद्वान् यदस्ते दाता पुरस्ताद्या मुदा जहार चक्रप्रविद्वान् प्रद्यस्सतस्रः तमेवं विद्वान् अमृत इह भवति नान्यपन्थाय अयनाय विद्यते यज्ञेन यज्ञमजायन्तां देवां तानि धर्माणि प्रथमान्यासान् तेहानाकं महिमानं च सन्तते यात्र पूर्वा साध्या सन्ति देवानाम् अभ्युद्धसम्भूतै पृथिव्यैरसच्चः विश्वकर्माणां समवर्तिताधि तस्य त्वष्ट विदधाद्रूपमेति तत्पुरुषस्य विश्वमाजातमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसा परस्तात् तमेवं विद्वान् अमृतम् इहं भवति नान्यपन्थाय विद्यते अयनाय प्रजापतिर्गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा पर्यायन्ति योनिं मारीचिनां पदमिच्यते वेदसां यो देवेभ्यो अतापति यो देवानां पुरोहितां पूर्वो यो देवेभ्यो जातां नमो रुचाय ब्राह्मणे रुचब्राह्मणे जनायन्तां देवा अग्रे तदब्रुवान् ब्राह्मणोऽस्य विद्यात् तस्य देवान् अशन्वशे ऋच्यते लक्ष्मीपत्न्यौ अहोरात्रे पार्वेषु नक्षत्राणि रूपान् आश्विनौ व्याप्तान् इष्टं मनिषाणाम् अमं मनिषाणां सर्वं मनिषाणाम् ओम तच्चं योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ओम शान्ति शान्ति शान्तिः। पुरुषः सूक्तं समाप्तः।